गावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम् न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः सचते गोपतिः सह न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम् योऽयं गावो मे दयथा कृशञ्चित् अश्लीलं चित्कृणुथा सुप्रतीकम् भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः सुप्रपाणे पिबन्तीः मावस्तेन ईशतमाघसगुंशः परिवो हेति रुद्रस्य वृञ्ज्यात् उपेदमुपपर्चनम् आसुघोषूपपृच्यताम् उपऋषभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम् न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः सचते गोपतिः सह न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम् योऽयं गावो मे दयथा कृशञ्चित् अश्लीलं चित्कृणुथा सुप्रतीकम् भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः सुप्रपाणे पिबन्तीः मावस्तेन ईशतमाघसगुंशः परिवो हेति रुद्रस्य वृञ्ज्यात् उपेदमुपपर्चनम् आसुघोषूपपृच्यताम्। उपर्षभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः सजते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेदयथा कृशञ्चित् अश्लीलञ्चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाजः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाघसगुंशः परिवो हेती रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुगोषूपपृच्यताम् उपर्षभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः सजते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेदयथा कृशञ्चित् अश्लीलञ्चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाजः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाघसगुंशः। परिवोहेति रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम् उपऋषभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः स च ते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेद यथा कृशञ्चित् अश्लीलं चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाघसगुंशः परिवोहेति रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम् उपऋषभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः स च ते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेद यथा कृशञ्चित् अश्लीलं चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः। शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाधसगुंशः परिवो हेती रुद्रस्य वृन्द्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम् उपऋषभस्य रेतसी उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति। उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः स च ते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः। इच्छामि धृता मनसा चिदिन्द्रम् यूयं गावो मेदयथा कृशञ्चित् अश्लीलं चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाधसगुंशः परिवो हेती रुद्रस्य वृन्द्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम् उपऋषभस्य रेतसी उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षति। उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः स च ते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः। इच्छामि धृता मनसा चिदिन्द्रम् यूयं गावो मेदयथा कृशञ्चित् अश्लीलं चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः। बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः। शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाधसगुंशः। परिवो हेती रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम्। उपऋषभस्य रेतसी। उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन्। सीदन्तु गोष्ठे रणयन्त्वस्मे। प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः। इन्द्रो यज्वने वृणते च शिक्षति। उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन्। अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः। नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च। ज्योगित्ताभिः सजते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते। न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु। गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात्। गावः सोमस्य प्रथमस्य भक्षः। इमाया गावस्य जनास इन्द्रः। इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेद यथा कृशञ्चित्। अश्लीलं चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः। बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः। शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाधसगुंशः। परिवो हेती रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम्। उपऋषभस्य रेतसी। उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन्। सीदन्तु गोष्ठे रणयन्त्वस्मे। प्रजावतीः पुरुरूपा इह स्युः। इन्द्राय पूर्वीरुषसो दुहानाः। इन्द्रो यज्वने वृणते च शिक्षति। उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन्। अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः। नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च। ज्योगित्ताभिः सजते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते। न सर्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु। गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात्। गावः सोमस्य प्रथमस्य भक्षः। इमाया गावस्य जनास इन्द्रः। इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेद यथा कृशञ्चित् अश्लीलञ्चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः स्वप्रपाणे पिबन्तीः। मावस्तेन ईशतमाघसगुंशः परिवो हेती रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम्। उपऋषभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे। प्रजावतीः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः। इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः सजते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सग्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः। इमाया गावः स जनास इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेद यथा कृशञ्चित् अश्लीलञ्चित्कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः शुद्धा अपः स्वप्रपाणे पिबन्तीः। मावस्तेन ईशतमाघसगुंशः परिवो हेती रुद्रस्य वृञ्ज्यात्। उपेदमुपपर्चनम् आसुघोषूपपृच्यताम्। उपऋषभस्य रेतसि उपेन्द्र तव वीर्ये। ॐ आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे। प्रजावतीः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः। इन्द्रो यज्वने वृणते च शिक्षति उपेद्ददाति नः स्वं मुषायति। भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम्। न तानशन्ति न तभाति तस्करः नैना अमित्रो व्यथिरादधर्षति। देवागश्च याभिर्यजते ददाति च ज्योगित्ताभिः सजते गोपतिः सह। न ता अर्वा रेणुककाटो अश्नुते न सग्गस्कृतत्रमुपयन्ति ता अभि। उरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः। गावो भगो गाव इन्द्रो मे अच्छात्। गावः सोमस्य प्रथमस्य भक्षः। इमाया गावस्य जनास इन्द्रः। इच्छामि धृता मनसा चिदिन्द्रम्। यूयं गावो मेद यथा कृशञ्चित्। अश्लीलञ्चित् कृणुथा सुप्रतीकम्। भद्रं गृहं कृणुथ भद्रवाचः। बृहद्वो वय उच्यते सभासु। प्रजावतीः सूयवसगुं ऋषन्तीः। शुद्धा अपः सुप्रपाणे पिबन्तीः। मावस्तेन ईशतमाघसगुंशः। परिवो हेती रुद्रस्य वृन्द्यात्। उपेदमुपपर्चनम्। आसुघोषूपपृच्यताम्। उपऋषभस्य रेतसि। उपेन्द्र तव वीर्ये।